विशेषशोभं गोविन्दमादिपुरुषं तमहं भजामि आलोलचन्द्रकलशध्वनमालवंशी रत्नांगदं प्रणयकेलिकलाविलासं श्यामं द्विभङ्गललितं नियतप्रकाशं गोविन्दमादिपुरुषं तमहं भजामि अङ्गानि यस्य सकलेन्द्रियवृत्तिमन्ति पश्यन्ति भान्ति कलयन्ति चिरं वेदेषु दुर्लभमदुर्लभमात्मभक्तो गोविन्दमादिपुरुषं तमहं भजामि पन्थस्तु कोटिशतवत्सरसम्प्रगाम्यो वायोरथापि मनसो मुनिपुङ्गवादं सोऽप्यस्ति यत्प्रपदचिन्म्य विचिन्तयत्वे गोविन्दमादिपुरुषं तमहं भजामि एकोऽप्यसोडचयतं जगदण्डकूटें यश्शक्तिरस्ति जगदण्डचयाददन्ता अन्धन्तरस्थपरमाणुचयन्तरस्तं गोविन्दमादिपुरुषं तमहं भजामि यद्भावभावितधियो मनुजस्तथैव सम्प्रक्वरूपमहिमा शनयानभूषा शुक्लैरमेव निगमा प्रतिथैः स्तुवन्ति गोविन्दमादिपुरुषं तमहं भजामि आनन्दचिन्मयरसा प्रतिभाविताभिः ताभिरेव निजरूपतया कलाभिः गोलोक एव निवसत्यखिलात्मभूतो गोविन्दमादिपुरुषं तमहं भजामि प्रेमाञ्जनाश्रुरितभक्तिविलोचनेन
शान्तः सदैव हृदयेषु विलोकयन्ति यं श्यामसुन्दरमचिन्त्यगुणस्वरूपं गोविन्दमादिपुरुषं तमहं भजामि ब्रह्मादिमूर्तिषु कलानि यमेन तिष्ठान् नानावतारमकरोद् भुवनेश किन्तु कृष्णः स्वयं समभवत् परमापुमाद्यो गोविन्दमादिपुरुषं तमहं भजामि यस्या प्रभा प्रभवतो जगदन्तकोटिकोटिविश्वेशवसुधादिविभूतिभिन्नं तद्ब्रह्म निष्कलमनन्तमशेषभूतं गोविन्दमादिपुरुषं तमहं भजामि माया हि यस्य जगदन्तशतानि श्रुते त्रैगुण्य तद्विषयवेदवितायमाना शत्वावलम्बि परषत्तं